श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीसुदर्शनसहस्रनामस्तोत्रं प्रणम्य शिरसा देवं नारायणमशेषगं रमावक्षुभुजकस्तूरी पङ्कमुद्रितवचसं सर्वशास्त्रार्थतत्त्वज्ञः पराशर्यस्तपोदनः हिताय सर्वजगतां नारदं मुनिमब्रवीत्। ज्ञानविद्याविशेषज्ञं कर्पूरधवलाकृतिं वीणावादनसन्तुष्टमानसं मरुतां परं हिरण्यगर्भसम्भूतं हिरण्याक्षादिसेवितं पुण्यराशिं पुराणज्ञं पावनीकृतदिक्तटं। श्रीव्यास उवाच देवर्षे नारद श्रीमान् साक्षात् ब्रह्माङ्ग सम्भव भवानशेषविद्यानां पारगस्तपसां निधिः वेदान्तपारगः सर्वशास्त्रार्थप्रतिभोज्ज्वलः परब्रह्मणि निष्णातः सच्चिदानन्दविग्रहः जगद्विताय जनितः साक्षादेव चतुर्मुखात् हन्यन्ते भवता दैत्या दैत्यारिभुजविक्रमैः कालोऽनुग्रहकर्ता त्वं त्रैलोक्यं द्वशेनद मनुष्या ऋषयो देवास्त्वया जीवन्ति सत्तम कुरुतृत्वे लोककार्याणां वरत्वे परिनिष्ठित पृच्छामि त्वामशेषज्ञं निदानं सर्वसम्पदं सर्वसंसारनिर्मुक्तं चिद्घनं शान्तमानसं यः सर्वलोकहितकृत्यं प्रशंसन्ति योगिनः इदं चराचरं विश्वं द्रुतं येन महामुने स्पृहयन्ति च यत्प्रीत्या यस्मै ब्रह्मादिदेवताः निर्माणस्थितिसंहारा यतो विश्वस्य सत्तम यस्य प्रसादात् ब्रह्माद्या लभन्ते वाञ्छितं फलं दारिद्र्यनाशो जायेत् यस्मिन् श्रुतिपथं गते विवक्षितार्थनिर्वाह मुखान्निस्सरतीह गीः नृपाणां राज्यहीनानां येन राज्यं भविष्यति अपुत्रः पुत्रवान् येन वन्द्या पुत्रवती भवेत् शत्रूणामचिरान्नाशो ज्ञानं ज्ञानेशिनामपि चतुर्वर्गफलं यस्य क्षणाद् भवति सुव्रत भूतप्रेतपिशाचाद्या यक्षराक्षसपन्नगाः भूतज्वरादिरोगाश्च यस्य स्मरणमात्रतः मुच्यन्ते मुनिशार्दूल येनाखिल जगद्धृतं तदेतदिति निश्चित्य सर्वशास्त्रविशारद सर्वलोकहितार्थाय ब्रूहि मे सकलं गुरो इत्युक्तस्तेन मुनिना व्यासेनामित तेजसा बद्धाञ्जलिपुटो भूत्वा सादरं नारदो मुनिः नमस्कृत्य जगन्मूलं लक्ष्मीकान्तं परात्परम् उवाच परमप्रीतः करुणामृतधारया आप्याययन् मुनीन् सर्वान् व्यासादीन् ब्रह्म तत्परान् श्रीनारदः बहिरन्तस्तमच्छेदि ज्योतिर्वन्दे सुदर्शनं येनाव्याहतसङ्कल्पं यस्तु लक्ष्मीधरं विदुः विनियोगः ॐ अस्य श्रीसुदर्शनसहस्रनामस्तोत्रमहामन्त्रस्य अहिर्बुद्ध्यो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीसुदर्शनमहाविष्णुर्देवता रं बीजं हुं शक्तिं फट् कीलकं रां ह्रीं रुं रैं रौं रः इति मन्त्रः श्रीसुदर्शनप्रसादसिद्ध्यर्थे जपे विनियोगः कराङ्गन्यासः ॐ रां अंगुष्ठाभ्यां नमः ॐ रौं तर्जनीभ्यां नमः ॐ रूं मध्यमाभ्यां नमः ॐ रैं अनामिकाभ्यां नमः ॐ रौं कनिष्ठिकाभ्यां नमः ॐ रः करतलकरपृष्ठाभ्यां नमः ॐ रां ज्ञानाय हृदयाय नमः ॐ ह्रीं ऐश्वर्याय शिरसे स्वाहा ॐ रूं शतद्यै शिखायै वषट् ॐ रैं बलाय कवचाय हुं ॐ रौं वीर्यायास्राय फट् ॐ रः तेजसे नेत्रभ्याम् औषट् अथ दिग्बन्धः ॐ टं टं पूर्वां दिशं चक्रेण बध्नामि नमश्चक्राय हुं फट् स्वाहा ॐ टं टम् आग्नेयीं दिशं चक्रेण बध्नामि नमश्चक्राय हुं फट् स्वाहा ॐ टं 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 यां दिशं चक्रेण बध्नामि नमश्चक्राय हुं फट् स्वाहा ॐ टं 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 नैऋतीं दिशं चक्रेण बध्नामि नमस्कराय हुं फट् स्वाहा ॐ टं टं वारुणीं ॐ टं टं वारुणीं दिशं चक्रेण बध्नामि नमस्कच्चार्य हुं फट् स्वाहा ॐ टं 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 वायवीं दिशं चक्रेण बध्नामि नमस्कच्चार्य हुं फट् स्वाहा ॐ टं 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 कौबेरीं दिशं चक्रेण बध्नामि नमश्चक्राय
नमश्चक्राय हुं फट् स्वाहा। ॐ टं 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 ऐशानीं दिशं चक्रेण बध्नामि नमश्चक्राय हुं फट् स्वाहा। ॐ टं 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 ऊर्ध्वां दिशं चक्रेण बध्नामि नमश्चक्राय हुं फट् स्वाहा। ॐ टं टं अधरां दिशं चक्रेण बध्नामि नमश्चक्राय हुं फट् स्वाहा। ॐ टं टं सर्वां दिशं चक्रेण बध्नामि नमश्चक्राय हुं फट् स्वाहा इति दिग्बन्धः। सुदर्शनस्य ध्यानं कल्पान्तर्कप्रकाशं त्रिभुवनमखिलं तेजसा पूरयन्तं रक्षाढ्यं पिङ्गकेशं रिपुकुलभयदं भीमद्रष्टां ठहासम्। शङ्खं चक्रं गदाब्जं पृथुतरमुसलं चापपाशाङ्कुशादीन् बिभ्राणं दोर्भिराद्यं मनसि मुररिपोर्भावये चक्रराजं। शङ्खं चक्रं गदाब्जं शरमसि मिषुदिं चापपाशाङ्कुशादीन् बिभ्राणं वज्रकेटं हलमुसलसत्कुन्तमृत्युग्रद्रष्टं ज्वालाकेशं त्रिनेत्रं ज्वलदनलभिनं हारकेयूरभूषं ध्यायेत् षट्कोणसंस्थं सकलरिपुजनप्राणसंहारचक्रम्। ककारादीनि षोडशनामानि कल्याणगुणसम्पन्नः कल्याणवसनोज्ज्वलः कल्याणाचलगम्भीरः कल्याणजनरञ्जकः कल्याणदोषनाशश्च कल्याणरुचिराङ्गकः कल्याणाङ्गदसम्पन्नः कल्याणाकारसन्निभः करालवदनोत्रासी करालाङ्गो भयङ्करः करालतनुजोद्यामः करालतनुभेदकः करञ्जवनमध्यस्थः करञ्जदधिभोजनः करञ्जारसुरसंहर्ता करञ्जमधुराङ्गकः खकारादीनि दश कञ्जनानन्दजनकः कञ्जनाहारभूषितः कञ्जनायुधबुद्धिव्यक्कनानखण्डगर्वः करान्तकः कररुचिः करदुःखैरसेवितः करान्तकः करोदारः करासुरविभञ्जनः। गकारादीनि द्वादश गोपालो गोपतिर्गोप्ता गोपश्रीनाथरञ्जकः गोजारुणतनुर्गोजो गोजारतिकृतोत्सवः गम्भीरनाभिर्गम्भीरो गम्भीरार्थसमन्वितः गम्भीरवैद्यमरुतो गम्भीरगुणभूषितः गकारादीन्येकादश गणरावो गणरुचिर्गणगम्भीरनिस्वनः घनागणो घनाशी च गणसन्तानदायकः गणरोचिर्गणचरो गणचन्दनचर्चितः गणहेतिर्गणभुजो गणोऽखिल सुरार्चितः डकारादीनि चत्वारि डकारावधिविभवो डकारो मुनिसम्मतः डकारवीतसहितो डकाराकारभूषितः चकारादीनि षट्शंशात् चक्रराजश्चक्रपतिश्चक्राधीशः सुचक्रभूः चक्रसेव्यश्चक्रधर चक्रभूषणभूषितः चक्रराजऋषिश्चक्रपालनतत्परः चक्रदुच्चक्रवरदश्चक्रभूषणभूषितः सुचक्रदी सुचक्राख्यः सुचक्रगुणभूषितः विचक्रश्च क्रनिरतश्चक्रसम्पन्नवैभवः चक्रदोश्चक्रदश्चक्र चक्रराजपराक्रमः चक्रनादश्चक्रचर चक्रगश्चक्रपाशकृत् चक्रव्यापी चक्रगुरुश्चक्रहारी विचक्रभृत् चक्राङ्गचक्रमहित चक्रवाकगुणाकरः आचक्रश्चक्रधर्मज्ञ चक्रकश्चक्रमर्दनः आचक्रनियमश्चक्रः सर्वपापविदूननः चक्रज्वालश्चक्रधर चक्रपालितविग्रहः चक्रवर्ती चक्रदायी चक्रकारी मदापहः चक्रकोटिमहानादश्चक्रकोटिसमप्रभः चक्रराजा वनचरश्चक्रराजान्तरोज्ज्वलः चञ्चलारातिदमनश्चल रवान्तरोमकृत् चञ्चलो मानसोल्लासी चञ्चलाचलभासुरः चञ्चलरातिनिरतश्चञ्चुलादिकचञ्चुलः चकारादीनि नवः छाययाखिलतापयश्छायामाधविभञ्जनः छायाप्रियो दिकरुचि छायावृक्षसमाश्रयः छायान्वित छाययार्चा छायादि सुखप्रदः छायाम्बरी परिधानश्छायात्माजनमुञ्चितः जकारादीनि षोडश जलजाक्षिप्रियकरो जलजानन्ददायकः
जलजासिद्विरुचिरो जलजालसमोबरः जलजालापसंस्तुत्यो जलजाताय मोदकृत् जलजाहारचतुरो जलजाराधनोत्सुकः जनकस्तुति संतुष्टो जनकारादितादिकः जनकामोदनपरो जनकानन्ददायकः जनकाद्यानसन्तुष्टहृदयो जनकार्चितः जनकानन्दजननो जनकृद्दयाम्बुजः जकारादीनि चत्वारि जञ्जामारुतवेगाढ्यो जञ्जामारुतसङ्गरः जञ्जामारुतसम्भ्रावो जञ्जामारुतविक्रमः टकारादीनि द्वे ञकाराम्बुजमध्यस्थो ञकारकृतसन्निधिः टकारादीनि नव टङ्कधारी टङ्कवपुष्ट टङ्कसंहारकारकः टङ्कचिह्नसुवर्णाभष्टङ्कारधनुरुज्ज्वलः टङ्काराग्रिसमाकारष्टङ्काररवमेधुरः टङ्कारकीर्तिबरिष्ठ टङ्कारानन्दवर्धनः डकारादीन्येकोनविंशतिः डम्बसंहतिसंहर्ता डम्बसन्ततिवर्धनः डम्बभृग्डम्बहृदयो डम्बदण्डनतत्परः डिम्बदृग्डिम्बकृड्डिभ्यो डिम्बसूदनतत्परः डिम्बपापहरो डिम्बसम्भावितपदाम्बुजः डिम्बरोद्यत्कटाम्बाजो डमरुद्यानतत्परः डमरूद्भवसंहर्ता डमरूद्भवनन्दनः डाडिमीवनमध्यस्थो डाडिमी कुसुमप्रियः डाडिमीफलसन्तुष्टो डाडिमीफलवर्जितः डकारादीन्यष्टौ डक्कामनोहरवपुड्डकारव विराजितः डक्कावाद्येषु निरतो डक्काधारणतत्परः डकारबीजसम्पन्नो डकाराक्षरमेधुरः डकारमध्यसदनो डकारविहितान्तरकः नकारादीनि चत्वारि नकारबीजवसतिर्नकारवासनोज्ज्वलः नकारातिगभीराङ्गो नकाराराधनप्रियः तकारादीनि चतुर्दश तरलाक्ष्मी महाहर्ता तारकासुरह्यतिर्हि तरुलोज्ज्वलहाराढ्यस्तरलस्वान्तरञ्जकः तारकासुरसंसेव्यस्तारकासुरमानितः तुरङ्गवदनस्तोत्रसन्तुष्टहृदयाम्बुजः तुरङ्गवदः श्रीमास्तुरङ्गवदनस्तुतः तमः पटलसञ्चन्नस्तमः सन्ततिमर्दनः तुमोनुदो जलशयस्तमः संवर्धनो हरः दकारादीनि चत्वारि तवर्णमध्यसंवासी तवर्णवरभूषितः तवर्णबीजसम्पन्नस्तवर्णरुचिरालयः दकारादीनि दश दरभृद्दरसाराक्षो दरह्युदरवञ्चकः दरफुल्लाम्बुजरुचिर्दरचक्रविराजितः दधि संग्रहणख्याग्रो दधि पाण्डरकीर्तिभृत् दद्यन्नपूजनरतो दधि वामनमोदकृत् दकारादीनि चतुर्विंशतिः धन्वीधनप्रियो धन्यो धनाधिपसमञ्चितः धरोधरावनरतो धनधान्यसमृद्धितः धनञ्जयो धनाध्यक्षो धनदो धनवर्जितः धनग्रहणसम्पन्नो सम्मतमानसः धनराजवनासक्तो धनराज यशशोभरः धनराजमदाहर्ता धनराजसमीडितः धर्मकृद्धर्मवृधर्मी धर्मनन्दन सन्नुतः धर्मराजो धनासक्तो धर्मज्ञाकल्पितस्तुतिः नकारादीनि षोडश नरराजावनायत्तो नरराजाय निर्भरः नरराजस्तुतगणो नरराजसमुज्ज्वलः नवतामरसोदारो नवतामरसेक्षणः नवतामरसाहारो नवतामरसारुणः नवसौवर्णवसनो नवनाथदयापरः नवनाथस्तुतनदो नवनाथसमाकृतिः नालिकानेत्रमहितो नालिकावलिराजितः नालिकागतिमध्यस्थो नालिकासनसेवितः पकारादीन्यष्टादश पुण्डरीकाक्षरुचिरः पुण्डरीकमदापहः पुण्डरीकमुनिस्तुस्त्यः पुण्डरीकसुह्यद्युतिः पुण्डरीकप्रभारम्यः पुण्डरीकनिबाननः पुण्डरीकाचसन्मानः पुण्डरीकदयापरः परः परागतिवपुः परानन्दपरात्परः परमानन्दजनकः परमान्नादिकप्रियः पुष्कराक्षकरोदारः पुष्कराजः शिवङ्करः पुष्करव्रातसहितः पुष्करारवसंयुतः अथ फकारादीनि नव फट्कारतः स्तूयमानः फट्काराक्षरमध्यकः फट्कारध्वस्तदनुजः
फट्कारासनसङ्गतः फलाहारः स्तुतफलः फलपूजा कृतोत्सवः फलदानरतोऽन्यन्तफलसम्पूर्णमानसः बकारादनि षोडश बलस्तुतिर्बलाधारो बलभद्रप्रियङ्करः बलवान् बलहारी च बलयुग्वैरिभञ्जनः बलदाता बलधरो बलराजितविग्रहः बलाद्वलो बलकरो बलासुरनिषूदनः बलरक्षणनिष्णातो सम्मोददायकः बलसम्पूर्णहृदयो बलसंहारदीक्षितः बकारादानि चतुर्विंशतिः भवस्तुतो भवपर्तिर्भवसन्तानदायकः भवध्वंसी भवहरो भवस्तम्भ न तत्परः भवरक्षणि निष्णातो भवसन्तोषकारकः भवसागरसंचेता भवसिन्धुसुखप्रदः भद्रदो भद्रहृदयो भद्रकार्यसमाश्रितः भद्रश्रीचर्चिततनुर्भद्रश्रीदानदीक्षितः भद्रपादप्रियो भद्रो ह्यभद्रवनभञ्जनः भद्रश्रीगानसरसो भद्रमण्डलमण्डितः भरद्वाजस्तुतपदो भरद्वाजसमाश्रितः भरद्वाजाश्रमरतो भरद्वाजदयाकरः मसारनीलरुचिरो मसारचरणोज्ज्वलः मसारसारसत्कार्यो मसाररांशुकभूषितः माकन्दवनसञ्चारी माकन्दजनरञ्जकः माकन्दानन्दमन्दारो माकन्दानन्दबन्धुरः मण्डलो मण्डलाधीशो मण्डलात्मा सुमण्डलः मण्डलेशो मण्डलान्तमण्डलार्चितमण्डलः मण्डलावननिष्णातो मण्डलाभरणीधरः मण्डलस्थो मण्डलाग्रो मण्डलाभरणाङ्कितः मधुदानवसंहर्ता मधुमञ्जुलवाग्भरः मधुदानादिकरतो मधुमङ्गलवैभवः मधुचेता मधुकरो मधुरो मधुराधिपः मधुवार्णसंहर्ता मधुसन्तानकारकः मधुमासाचितिरुचिरो मधुमासविराजितः मधुपुष्टो मधुतनुर्मधुगो मधुसंवरः मधुरो मधुराकारो मधुराम्बरभूषितः मधुरानगरीनाथो मधुरासुरभञ्जनः मधुराहारनिरतो मधुराह्लाददक्षिणः मधुराभ्योजननयनो मधुराधिपसङ्गतः मधुरानन्दचतुरो मधुरारातिसङ्गतः मधुराभरणोल्लासी मधुराङ्गदभूषितः मृगराजवनीसक्तो मृगमण्डलमण्डितः मृगाधरो मृगपतिर्मृगारातिविदारणः यकारादानि दश यज्ञप्रियो यज्ञवपुर्यज्ञसम्प्रीतमानसः यज्ञसन्ताननिरतो यज्ञसम्भारसम्भ्रमः यज्ञयज्ञो यज्ञपदो यज्ञसम्पादनोत्सुकः यज्ञशालाकृतावासो यज्ञसम्भावितान्नकः रेफादीनि विंशतः रसेन्द्रो रससम्पन्नो रसराजो रसोत्सुकः रसान्वितो रसधरो रसचेलो रसाकरः रसजेता रसश्रेष्ठो रसराजाभिरञ्जितः रसतत्त्वसमासक्तो रसधारपराक्रमः रसराजो रसधरो रसेशो रसवल्लभः रसनेता रसावासो रसोत्करविराजितः लकारादीन्यष्टौ लवङ्गपुष्पसन्तुष्टो लवङ्गकुसुमोचितः लवङ्गमध्यस्थो लवङ्गकुसुमोत्सुकः लतावलिसमायुक्तो लतारससमर्चितः लताभिरामतनुबृल्लतातिलकभूषितः वकारादीनि सप्तदश वीरस्तुतपदाम्बोजो विराजगमनोत्सुकः विराजपत्रमध्यस्थो विराजरससेवितः वरदो वरसम्पन्नो वरो वरसमुन्नतः वरस्तुतिर्वर्धमानो वरदृग्वरसम्भवः वरदानरतो वर्यो वरदानसमुत्सुकः वरदानार्हृदयो वरवारणसंयुतः शकारादनि पञ्चविंशतिः शारदास्तुतपदाब्जः शारदाम्बोजकीर्तिभृत् शारदाम्बोजनयनः शारदाध्यक्षसेवितः शारदापीठवसतिः शारदादिप्रसन्नुतः शारदावासदमनः शारदावासभासुरः शतक्रतुस्तूयमानः शतक्रतुपराक्रमः शतक्रतुसमैश्चर्यं शतक्रतुमदापहः शरचापधरः श्रीमान् शरसम्भववैभवः शरपाण्डरकीर्तिश्री शरत्सार सलोचनः शरसङ्गमसम्पन्नः शरमण्डलमण्डितः शरातिक शरधरः शरलालसः शरोद्भवसमाकारः शरयुध्वविशारदः शरबृन्दावनरतिः शरसम्मतविक्रमः षट्पदः षट्पदाकारः षड्दावलिसेवितः षट्पदाकारमधुरः षट्पदी षट्पदोद्गतः
षडङ्गवेदविनुतः षडङ्गपदमेधुरः षट्पद्मकवितावासः षड्बन्धुरचितद्युतिः षड्बन्धुमध्यवसतिः षड्बन्धुविशदीकृतः षडाम्नाय स्तूयमानः षडाम्नायान्तरस्थितः षट्शक्तिमङ्गलवृतः षट्चक्रकृतशेखरः सकारादनि विंशतिः सारसारसाङ्गः सारसारसलोचनः सारदीप्तिः सारतनुः सारसाक्षकरप्रियः सारदीपी सारकृपः सारसावनकृज्वलः सारङ्गसारदमनः सारकल्पितकुण्डलः सारसारण्यवसतिः सारसारवमेधुरः सारगानप्रियः सारसारसारसुपण्डितः सुद्रक्षक सदा मोदी सदानन्दनदेशिकः सद्वैद्यन्तवन्दचरणः सद्वैतोज्ज्वलमानसः हकारादनि चतुष्षष्टिः हरिजेतो हरिरतो हरिसेवापरायणः हरिवर्णो हरिचरो हरिगो हरिवत्सलः हरिद्रो हरिसंस्तुतो हरिध्यानपरायणः हरकल्पान्तसंहर्ता हरिसारसमुज्ज्वलः हरिचन्दनलिप्ताङ्गो हरिमानससम्मतः हरिकारुण्यनिरतो हंसमोचनलालसः हरिपुत्राभयकरो हरिपुत्रसमञ्चितः हरिधारणसंनिध्यो हरिसम्मोददायकः हेतिराजो हेतिधरो हेतिनायकसंस्तुतः हेतिर्हरिहेतिर्वपुर्हतिहेतिहा हेतिवर्धनः हेतिहन्ता हेतियुद्धकरो हेतिविभूषणः हेतिदाता हेतिपरो हेतिमार्गप्रवर्तकः हेतिसन्ततिसम्पूर्णो हेतिमण्डलमण्डितः हेतिदानपरः सर्वहेत्युग्रपरिभूषितः हंसरूपी हंसगति हंससन्नुतवैभवः हंसमार्गरतो हंसरक्षको हंसनायकः हंसदृग्गोचरतनुर्हंससङ्गीततोषितः हंसजेता हंसपतिर्हंसगो हंसवाहनः हंसजो हंसगमनो हंसराजसुपूजितः हंसवेगो हंसधरो हंससुन्दरविग्रहः हंसवत्सुन्दरतनुर्हंससङ्गतमानसः हंसस्वरूपसारज्ञो हंससन्नतमानसः हंससंस्तुतसामर्थ्यो हरिरक्षणतत्परः हंससंस्तुतमाहात्म्यो हरपुत्रपराक्रमः चकारादनि द्वादश नामानि श्रीरार्णवसम्भूतः क्षीरसम्भवभावितः क्षीराब्धिनाथसंयुक्तः क्षीरकीर्तिविभासुरः क्षणदारवसंहर्ता क्षणदारवसम्मतः क्षणदाधीशसंयुक्तः क्षणदानकृतोत्सवः क्षीराभिषेकसन्तुष्टः क्षीरपानाभिलाषुकः क्षीराज्यभोजनासक्तः क्षीरसम्भववर्णकः फलश्रुतिः इत्येतत्कथितं दिव्यं सर्वपापप्रणाशनं सर्वशत्रुक्षयकरं सर्वसम्पत्प्रदायकं सर्वसौभाग्यजनकं सर्वमङ्गलकारकं सर्वदारिद्र्यशमनं सर्वोपद्रवनाशनं सर्वशान्तिकरं गुह्यं सर्वरोगनिवारणम् अन्तिबन्धग्रहहरं सर्वदुःखनिवारकं नाम्नां सहस्रं दिव्यानां चक्रराजस्य सम्पतेः नामानि हेतिराजस्य ये पठन्तिह मानवः तेषां भवन्ति सकलाः सम्पदो नात्र संशयः इति श्री सुदर्शन सहस्रनाम स्तोत्रं समाप्तम्।